तत्र मङ्गलं करोति मैत्रेयी गुरुकुलस्य छात्रा सुस्मिता इति। अष्टाध्यायी जगन्माता यस्य चित्तात् समुत्थिता वेदानामुपकाराय तस्मै पाणिनये नमः। अष्टकं पाणिनेर्दिव्यं शब्दशास्त्रमलौकिकम् आकुमारय्यशो यस्य तस्मै पाणिनये नमः। शब्दरत्नाकरोद्भूतम् शैवं रत्नचतुर्दशम् शास्त्रे येन समायोजि तस्मै पाणिनये नमः। व्याकृत्य दर्शितं येन त्रय्या वाचः परं पदम् सिद्धिसोपानभूतं यत् तस्मै पाणिनये नमः। शब्दब्रह्म समाराध्य कृतवान् यो विलक्षणम् सर्वाश्चर्यमयं शास्त्रम् तस्मै पाणिनये नमः। तस्मै पाणिनये नमः। सम्प्रति अत्र विद्यमानानां विदुषां परिचयं करिष्यामि। प्रोफेसर् रामचन्द्रभट्टाः कोटेमने इति। एते वेदविज्ञानशोधसंस्थानस्य अध्यक्षाः वर्तन्ते। यस्व्यास विश्वविद्यालयस्य भूतपूर्वकुलपतयः वर्तन्ते। गुरुकुलत्रयस्य मार्गदर्शकाः इमे विद्यन्ते। एतेभ्यः कार्यशालाम् इमां प्रति स्वागतं व्याहरामि। एवं प्रोफेसर् के.ई. धरणीधरन् आचार्याः अत्र विद्यन्ते। एते न्याये, मीमांसायाम्, अद्वैतवेदान्ते इत्यादि नैकेषु शास्त्रेषु निष्णाताः छात्रवत्सलाः वर्तन्ते। बहवः छात्राः एतैः प्रेरिताः शोधकार्ये अत्यन्तं कृतकार्याः वर्तन्ते। प्रायः 40 छात्राः एतेषां निकटे PhD विद्यावारिधिं कृतवन्तः। पाण्डिचेरी विश्वविद्यालयस्य संस्कृतविभागस्य भूतपूर्व अध्यक्षाश्च इमे वर्तन्ते। सम्प्रति तत्परिपालकाः इमे सन्ति। एते अस्यां कार्यशालायां सारस्वत अतिथिरूपेण भवन्ति। एतेभ्यः स्वागतं व्याहरामि। नमस्क्रियन्ते नमस्क्रियन्ते। महद्भ्यो नमः। महद्भ्यो नमः। नमस्कारः। नमस्कारः। नमांसि आचार्य। नमांसि। एवं अन्येपि विद्वांसः वर्तन्ते। प्रोफेसर् जे कृष्णन् महाभागाः। एते अद्वैतवेदान्ते न्याये च कृतभूरि परिश्रमाः शिष्यवत्सलाः वर्तन्ते। पाण्डिचेरी विश्वविद्यालयस्य संस्कृतविभागस्य अध्यक्षाः इमे वर्तन्ते। बहून् शोधमार्गे एते प्रेरितवन्तः सन्ति। अस्यां कार्यशालायाम् एतेपि सारस्वत अतिथिरूपेण भवन्ति। एतेभ्यः अपि स्वागतं व्याहरामि। स्वागतम् आचार्य। नमो नमः। अधुना इमां कार्यशालाम् उद्दिश्य कृष्णन् वर्याः स्वाशयं प्रकटयन्तु इति अहं प्रार्थये। नमस्सभायै सुरसरस्वती प्रेयांसः श्रेयांसः विद्वांसः अन्तेवासिनश्च दृश्यमाने नामरूपात्मके जगति शब्दमन्तरा अर्थस्य व्यवहार प्रयोजकं ज्ञानम् अपि नोदेति। उक्तं च न सोऽस्ति प्रत्ययो लोके यः शब्दानुगमादृते
అనువిద్ధమివ జ్ఞానం సర్వం శబ్దేన భాసతే ఇతి. యదా కస్యాపి శబ్దరాశేః సౌవిధ్యేన జ్ఞానం వ్యాకరణమంతరా న భవతి తదా సప్తద్వీపా వసుమతి త్రయో లోకాః చత్వారో వేదాః సాంగాః సరహస్యాః బహుధా భిన్నాః ఏకశతం అధ్వర్యుశాఖాః సహస్రవర్త్మా సామవేదः ఏకవింశతిధా వాంగ్వృత్యం నవధా అథర్వణో వేదः వాకో వాక్యం ఇతిహాసः పురాణం ఇత్యేతావాన్ శబ్దస్య ప్రయోగ విషయः ఇతి. బృహస్పతిః ఇంద్రాయ దివ్యం వర్షసహస్రం ప్రతిపదోక్తానాం శబ్దానాం శబ్దపారాయణం ప్రోవాచ తథాపి నాంతం జగామ ఇతి. మహాభాష్యేన యస్య సంస్కృత శబ్దరాశేః మహాప్రయోగ విషయత్వం అపరిమితత్వం చ తస్య సౌవిధ్యేన జ్ఞానం వ్యాకరణమంతరా న సంభవతి. యద్యపి అస్య సంస్కృత శబ్దరాశేః అనాయాసేన జ్ఞానాయ నవవిధం వ్యాకరణమస్తి ఐంద్రం చాంద్రం ఇత్యాది, తథాపి లౌకిక అలౌకిక సకల శబ్ద వ్యుత్పాదకత్వాత్ సముపనిబద్ధకత్వాచ్చ సంక్షిప్తత్వాచ్చ పాణినీయమేవ వ్యాకరణాంతరేషు ప్రధానమితి వయం జానీమః. ఉక్తం చ కానాదం పాణినీయం చ సర్వశాస్త్రోపకారకం ఇతి. ఏతాని విషయాని మనసి నిధాయ పాండిచ్చేరీస్థ సంస్కృత విభాగः ఏవం వేద విజ్ఞాన శోధ సంస్థాన సహయోగేన ఆయోజితా ఇయం కార్యశాలా లక్ష్యలక్షణే వ్యాకరణమితి. తత్ర ఆగతేభ్యః సర్వేభ్యః మమ ప్రణతి పురస్సరం నమోవాకం వదామి. రామచంద్ర భట్ట మహోదయస్యాపి మమ సాంజలిబద్ధం ధన్యవాద సంతతిం సప్రణతి వితరామి. న కశ్చిదపి వంచితో జగతి దోషలేశైర్విధివిధేరపి నరైః కృతే కిం అకలంక విద్వేషణ గుణైకకలనాదరాః పరిహరంతి దోషాన్ పరం ప్రకాశనపరాః ఖలాః ప్రకటయంతి తానుత్సుకాః ఇతి నివేదనమేవ పర్యాప్తం మన్యే. సర్వేభ్యః ధన్యవాదాः. నమో నమః ఇత్యుక్త్వా విరమామి. धन्यवादाः आचार्याः. सम्प्रति धरणीधरन् आचार्याः प्रार्थ्यन्ते कार्यशालाम् इमाम् उद्दिश्य वाक्यद्वयेन अस्मान् उद्बोधयन्तु इति. सर्वेभ्यः सारस्वत सेवापरेभ्यः विद्वद्भ्यः विद्वत् कुल श्रेष्ठेभ्यः भट्ट गुरुवरेभ्यः इयं या कार्यशाला प्रवर्तमाना तस्याः अस्माकम् अभिलषितं लक्ष्यं एतदेव वर्तते यच्च व्याकरणमधिकृत्य अप्रकम्प्य
वाक्यं ज्ञानं मन्त्रकालम् आरभ्य एतावत्पर्यन्तं समानरूपं देदीप्यते तस्य ज्ञानस्य प्रकाशस्य कश्चन अवसरः सर्वेषु मादृशेषु पामरेष्वपि पतेत् इति। अर्थात् इदमेव व्याकरणस्य वैशिष्ट्यम् अस्ति। अन्यशास्त्रापेक्षया इदमेव शास्त्रं मंत्रात्मकं तंत्रात्मकं यंत्रात्मकं च स्थानं लब्ध्वा स्वस्वरूपं कथमपि अपरिवृत्य तथैव शोभते। अर्थात् मंत्रात्मकस्य वेदराशेः व्याख्यानं व्याकरणं विना न भवति। तथैव तंत्रात्मकस्य चतुर्दश विद्यास्थानस्य यथार्थं तत्त्वम् अवगमयितुं व्याकरणं विना न कोऽपि समर्थः भवति तत्त्वम् अवगन्तुम्। एतद् अतएव मीमांसाशास्त्रे व्याकरणाधिकरणम् इति एकम् अधिकरणमेव अस्य शास्त्रस्य नाम मीमांसापेक्षया एतत् शास्त्रान्तरं भवति। अस्य समर्थनाय जैमिनेः एव एकं प्रवर्तनं तत्र प्रकाशितमस्ति अधिकरणरूपेण। तथैव यंत्रात्मके अस्मिन् जगति इदमेव व्याकरणं समानरूपतया नाम मंत्रकाले तंत्रकाले या च पद्धतिः गतिः व्याकरणस्य वर्तते सैव गतिः यंत्रात्मके नाम कंप्यूटर युगेपि अतीव उपयुज्यमाना वर्तते इति चेत् इतोपि व्याकरणशास्त्रस्य किमपि वैशिष्ट्यं वक्तुं न वयं पारयामः इत्येव मम अभिप्रायः। अतः तादृशं व्याकरणम् अधिगन्तुं कश्चन अवसरः अस्माकं भवेदिति किञ्चिदिव मनीषा आसीत् मनसि। तत् अस्माभिः निवेदितं वेदविज्ञानगुरुकुलं तु अस्माकं पक्षतः यत्र भ्राता सहोदरः इतिवत् यत्र रामचन्द्रस्य ईदृशी पद्धतिः वर्तते। अतः यत्र च रामचन्द्र प्रभृतयः विराजन्ते तादृशं गुरुकुलम् अस्माकं कृते सहोदररूपम् इति कृत्वा तत्र अस्माकं प्रस्तुतिः तत्र प्रस्तुता आसीत्। तथैव
स च प्रयासः कार्यान्वयरूपेण अद्य अस्माकं पुरतः समुल्लसति। वस्तुतः तद्विषये वयं धन्याः। ये च प्रतिभागिनः अत्र सन्ति सर्वेपि धन्याः। एतादृशानां महनीयानां यद्यपि एते युवानः अस्माकं मनसि तथैव आसीत्, युवा स्यात् साधुयुवाध्यायकः, आशिष्ठो दृढिष्ठो बलिष्ठः इति यथा वैदिकं वचनं विद्यते तदनुसारं युवकपुरस्सरमेव अयं कार्यक्रमः भवेत् इत्येव अस्माकं मनीषा। तत्र प्रेरकत्वेन आचार्याः भट्टवर्याः गुरुचरणाः स्युः इत्येव अस्माकं कामना आसीत्। यत्र च संयोजकरूपेण स्वयं बलिष्ठाः महाबलेश्वराः नाम्नैव रूपेणापि, अतः तादृशेषु विद्वत्सु वर्तमानेषु सत्सु इयं कार्यशाला अतीव वर्धमाना भवेदिति अयं वस्तुतः उपक्रमः इतः परमपि अस्माकं चिन्तनमस्ति। अतः इदं तु एतत् अंकुरार्पणं भवति अस्याः कार्यशालायाः। विभिन्नेषु विषयेषु एतादृशं सत्रम् अवश्यम् आभ्यां संस्थाभ्याम् इतोपि प्रकल्पनीयम् इति अस्माकम् आशा। सा च आशा वेदमात्रा अवश्यं तु पूर्यते इति दृढीयान् विश्वासः अस्मासु विद्यते। अतः प्रतिभागिनां कृते इदञ्च निवेदनम्, अयं यः शोभनावसरः अस्माकं पुरतः प्राप्तः विद्यते तस्य अवसरस्य यावच्छक्ति लाभप्राप्तिः अस्माकं भवेत् तथा भवन्तः प्रयतन्ते इति चेत् अस्माकम् उद्यमस्य साफल्यं भवति। वस्तुतः तथा भवन्तः प्रयतेरन् इति विश्वासः अस्ति। तथापि अस्माकं तु इदञ्च यत् कर्तव्यं निवेदनरूपम् इति कृत्वा एतदपि अत्र सूचयित्वा सर्वेभ्यः नमस्कारपूर्वकं मम वन्दनं समर्प्य विरमामि। रविः। धन्यवादाः आचार्यः। अस्यां सभायां वेदविज्ञानगुरुकुलस्य प्राचार्याः, वेदविज्ञानशोधसंस्थानस्य निदेशकाः डाक्टर् महाबलेश्वरभट्टाः अपि समुपस्थिताः सन्ति। तेभ्यः अपि धन्यवादं व्याहरामि। अधुना कार्यशालायाः अस्याः अध्यक्षान् रामचन्द्राचार्यान् अनुरुन्धे स्वाभिप्रायं प्रकटयन्तु इति। ओम नमः प्रणवार्थाय शुद्धज्ञानैकमूर्तये निर्मलाय प्रशान्ताय दक्षिणामूर्तये नमः। शब्दार्थौ सत्कविरिव द्वयं विद्वान् अपेक्षते इति माघः। अतः शब्दसाधुत्व विषये वयं सर्वदा बद्धादराः।
अतः स्फुटता न पदैरपाकृता न च न स्वीकृतम् अर्थगौरवम् रचिता पृथगर्थता गिराम् न च सामर्थ्यम् अपोहितं क्वचित् इति भारविः अर्थगौरव विषये बद्धादरः कविः महान् कविः एवम् अभिप्रैति। एतदेव लक्ष्यम् अस्माकम्। पदविषये स्फुटता सर्वात्मना पालनीया, अर्थगौरवञ्च पालनीयम्, पृथगर्थतापि व्यञ्जनीया। काव्यस्यात्मा ध्वनिः इत्यपि पुरोवाच आनन्दवर्धनः। अतः पृथगर्थतापि पालनीया। यथा घण्टायाः उद्घोषे तरङ्गात्तराङ्गान्तरम् उत्पद्यते तद्वदेव वाक्षु नानावृत्त्या अभिधया लक्षणया व्यञ्जनया तादृश अर्थवैविध्यं वैचित्र्यं स्फुरेत्। न च सामर्थ्यम् अपोहितं क्वचित्। सामर्थ्यम्, अतः शब्द सामर्थ्यं लिंगम् इत्यादिकम् उच्यते। व्याकरणशास्त्रतः ऊहापोहनिपुणाः भवेयुः छात्राः साधकाः। रक्षोहागमलघ्वसन्देहाः प्रयोजनं तत्प्रयोजनं प्रपित्सितम्। एतादृश गोष्ठ्याः विदुषां मार्गदर्शनेन भागवाभाजाम् उत्साह सोत्साह मनोवृत्त्या निरन्तरं योगमार्गेण गच्छतां विद्वद्वराणाम् अन्तर्वाणिनां च प्रेरणया इयं संगोष्ठी विशेषेण फलदायिनी भवतु, वर्धताम् अभिवर्धताम्। एतादृश प्रक्रिया शास्त्र संप्रदाय रक्षणाय आर्षमार्ग प्रवर्तने सौकर्याय सुखबोधाय इति अहं भगवन्तं प्रार्थयामि। ओम स्वस्ति। धन्यवादाः आचार्यः। सम्प्रति कार्यशालायाः अस्याः पाठकानां परिचयं करिष्यामि। तत्रादौ डॉक्टर तिलकराव महोदयाः विद्यन्ते। एते वेदविज्ञानगुरुकुले एव अधीत्य कानिचन वर्षाणि अत्रैव छात्रान् पाठितवन्तः। अष्टाध्यायी प्रवेशः, कारिकाकरः इत्यादि पुस्तकानां लेखकाः इमे वर्तन्ते। अधुना चाणक्य विश्वविद्यालये सह प्राध्यापकत्वेन कार्यं निर्वर्तयन्तः सन्ति। तेभ्यः अपि स्वागतं व्याहरामि। धरणीधरनाचार्याणाम् अन्तिकेव PhD कृतं तैः, तेषां मार्गदर्शने एव उल्लेखनीयोऽयम् अंशः। निश्चयेन एवं द्वितीयः विद्वान् रवि गोपालभट्टः वेदविज्ञानगुरुकुले अधीत्य अत्रैव छात्रान् पाठयन्तः सन्ति। तेभ्यः अपि स्वागतं व्याहरामि। अत्र उद्घाटनकार्यक्रमः परिसमाप्यते। इतः परं कार्यशाला सम्बद्धाः सूचनाः प्रदीयन्ते। श्री गुरुभ्यो नमः। श्री गुरुभ्यो नमः। कार्यशाला सम्बद्धाः काश्चन सूचनाः वर्तन्ते। अत्र यदा पाठः भवति मध्ये प्रश्नाः न कर्तव्याः,
पाठोत्तरं प्रश्नोत्तरस्य अवकाशो भवति, तदा सर्वेपि प्रश्नं कर्तुम् अर्हन्ति। एतत् कार्यशालायां ये भागं गृह्णन्ति तेभ्यः सर्वेभ्यः अपि प्रमाणपत्रं प्रदीयते। तदर्थम् एकं गूगल् फार्म् निर्माणं कुर्मः। तत्र भवद्भिः स्वनाम इत्यादिकं पूरणीयं भवति। तदनुरोधेन प्रमाणपत्रम् उपलभ्यते। अत्र 5 दिनेषु इयं कार्यशाला प्रचलति। प्रतिदिनं सायङ्काले 6 वादने कार्यशाला आरभ्यते, 8 वादने परिसमाप्यते। 5 दिनेषु के आचार्याः कान् अंशान् बोधयन्ति इति अहं निरूपयामि। प्रथमे दिने अहं रविः व्याकरणस्य इतिहासम् आश्रित्य निरूपयामि। इतिहासः व्याकरणस्य कः अवर्तत, सम्प्रति व्याकरणमाश्रित्य अन्तर्जालेषु कानि साधनानि उपयुज्यमानानि सन्ति तद्दृष्ट्या एकं डेमो अपि दर्शयिष्यामि। द्वितीयदिने को नाम शब्दः व्याकरणदृष्ट्या इति अंशमाश्रित्य महाभाष्यस्य पस्पशाह्निके विद्यमानं विचारम् अहमेव निरूपयिष्यामि। तृतीये दिने शब्दस्य प्रयोगे धर्मः उत शब्दस्य ज्ञाने धर्मः इत्यादि अंशान् आश्रित्य लक्ष्यलक्षणे व्याकरणम् इति या परिकल्पना अस्ति तदाश्रित्य च विद्वान् अरुणः सम्प्रति अस्य कार्यक्रमस्य निरूपणं यः कृतवान् सः निरूपयति। चतुर्थे पञ्चमे च दिने तिलकाचार्याः शब्दार्थनिर्णयक्रमस्य विषये उपपादयन्ति। शब्दस्य बहवः अर्थाः सन्ति, परन्तु संयोगविप्रयोगादि सामग्रीभिः कथम् अर्थनिर्णयः कर्तव्यः इत्यंशं निरूपयन्ति। पश्चात् वाक्यपदीये शब्दविषयकविचाराः के कृताः तान् अंशान् निरूपयन्ति इति 5 दिनानां समयसारिणी इयं वर्तते। इतोऽग्रे अद्यतन पाठांशस्य प्रथमभागः यः वर्तते व्याकरणस्य इतिहासः इति, तद्विषयं वयं सम्प्रति पश्यामः। लक्ष्यलक्षणे व्याकरणं व्याकरणशास्त्रपरम्परा इति प्रकृतः अयं विचारः। व्याकरणं नाम किम् इति पृष्टे बह्व्यः व्युत्पत्तयः प्रदर्शिताः। तत्र प्रधाना इयं व्युत्पत्तिः व्याक्रियन्ते व्युत्पाद्यन्ते शब्दाः अनेन इति व्याकरणम् इति। येन शब्दसंस्कारः क्रियते तच्छास्त्रं व्याकरणम् इति। तत्र व्याकरणस्य विषये प्रसिद्धः एकः श्लोकः प्रशंसारूपः। पाणिनीयं महाशास्त्रं पदसाधुत्वलक्षणं सर्वोपकारकं ग्राह्यं कृत्स्नं त्याज्यं न किञ्चन इति। पुनरपि पाणिनीयशिक्षायां व्याकरणस्य विषये इत्थं प्रतिपादितं। छन्दः पादौ तु वेदस्य हस्तौ कल्पोऽथ पठ्यते ज्योतिषामयनं चक्षुः निरुक्तं श्रोत्रमुच्यते शिक्षा घ्राणं तु वेदस्य मुखं व्याकरणं स्मृतं तस्मात् सांगमधीत्यैव ब्रह्मलोके महीयते इति। अत्र व्याकरणं वेदस्य मुखम् इति व्याकरणस्य प्राधान्यं प्रतिपादितम्। अत्र व्याकरणशास्त्रपरम्परायां ब्रह्मसम्प्रदायः महेश्वरसम्प्रदायः इति सम्प्रदायद्वयं परिगणितमस्ति। व्याकरणस्य प्रथमप्रवक्ता ब्रह्मा इत्यपि एकः पन्थाः वर्तते।
ब्रह्मा बृहस्पतये प्रोवाच बृहस्पतिरिन्द्राय इन्द्रो भरद्वाजाय भरद्वाजः ऋषिभ्यः ऋषयो ब्राह्मणेभ्यः इति ऋक्तन्त्रे विद्यमानेन वाक्येन इदमवगम्यते ब्रह्मा व्याकरणस्य प्रथम प्रवक्ता अवर्तत इति। व्याकरणस्य आद्य संस्कर्ता इंद्रः इति अपि परंपरा। महाभाष्यस्य पस्पशाह्निके अयं विचारः आगतः। बृहस्पतिः इन्द्राय दिव्यं वर्षसहस्रं प्रतिपदोक्तानां शब्दानां शब्दपारायणं प्रोवाच नान्तं जगाम। बृहस्पतिश्च प्रवक्ता इन्द्रश्च अध्येता। दिव्यं वर्षसहस्रम् अध्ययनकालः न चान्तं जगाम इति अत्र इंद्रकालीनः एकः विचारः प्रतिपादितः। बृहस्पतिः गुरुः वर्षसहस्रं मानुषवर्षं न दिव्यं दैवं वर्षसहस्रं शब्दानां शब्दपारायणं इंद्राय प्रोवाच। तथापि व्याकरणाध्यापनं न समाप्तम् इति तत्रत्य विचारः तेनापि अवगम्यते। इंद्रः व्याकरणस्य आदिसंस्कर्ता इति। तत्रैव विचारान्तरं वाग्वै पराच्य व्याकृता वदत् ते देवाः इंद्रमब्रुवन् इमान्नो वाचं व्याकुर्विति इत्यादि मंत्रे तामिन्द्रो मध्यतो अवक्रम्य व्याकरोत् इति इंद्रः शब्दान् व्याकरोत् इति तैत्तिरीय संहितायां विद्यमानं वाक्यं प्रमाणम्। अस्य वाक्यस्य व्याख्यानवेलायां सायणाचार्याः एवं लिखन्ति ताम् अखण्डां वाचं मध्ये विच्छिद्य प्रकृति प्रत्यय विभागं सर्वत्र अकरोत् इति। इदमपि एकं प्रमाणं व्याकरणस्य संस्कर्ता आदिसंस्कर्ता इंद्रः इति। इयम् एका परंपरा संप्रदायः। द्वितीयः संप्रदायः महेश्वर संप्रदायः इति। महाभारतस्य शांति पर्वणि शिवसहस्रनाम्नि एवं किञ्चित् प्रतिपादितं। वेदात् षडङ्गान् उद्धृत्य इति किञ्चित् वाक्यमागतम्। एवञ्च वेदात् षट् अपि अङ्गानि उद्धृतवान् महेश्वरः इति। तस्माच्च व्याकरणस्यापि उद्धर्ता महेश्वरः इति ज्ञायते। महेश्वरात् अयं सम्प्रदायः समागतः इति एकं मतम्। निरुक्तेपि एतद्विषययुक्तं बिल्वग्रहणाय इमं ग्रन्थं समाम्नाशिषुः वेदञ्च वेदाङ्गानि च इति। एतस्मादपि ज्ञायते महेश्वरः वेदाङ्गानाम् उद्धर्ता। तस्मात् एका परंपरा एकः संप्रदायः समारब्धः इति। अत्रैव अष्टव्याकरण परंपरा अष्टव्याकरणानि आसन् इति च तत्र तत्र ग्रन्थेषु अस्माभिः श्रुतमस्ति। बोपदेवस्य कविकल्पद्रुमाख्ये ग्रन्थे व्याकरणस्य अष्ट प्रवक्तारः उल्लिखिताः सन्ति। इन्द्रश्चन्द्रः काशकृत्स्नापिशली शाकटायनः पाणिन्यमरराजेन्द्राः जयन्त्यष्टादिशाब्दिकाः इति अष्टानां वैयाकरणानां विषये उल्लिखितं। तैः उक्तानि व्याकरणानि ऐन्द्रं चान्द्रं काशकृत्स्नम् इत्यादि रूपेण प्रसिद्धानि सन्ति। अयं श्लोकः कस्मिंश्चित् वैष्णवग्रन्थे निरूपितः सम्प्रति सर्वत्र उपलभ्यते। ऐन्द्रं चान्द्रं काशकृत्स्नं कौमारं शाकटायनं सारस्वतं चापिशलं शाकल्यं पाणिनीयकं। शाकल्यम् इति तत्र एकः वर्णदोषः जातः। शाकल्यं पाणिनीयकम् इति भवेत्। इतोऽग्रे व्याकरणशास्त्रस्य प्राधान्येन विभागत्रयम् अभियुक्ताः परिकल्पयन्ति। तमंशं प्रतिपादयामि।
छान्दसमात्रम् इति वेदमात्रोपयोगी व्याकरणं प्रातिशाख्यादिकं तत्र अन्तर्भवति। लौकिकमात्रं व्याकरणमिति कातन्त्रादिव्याकरणं सम्प्रति अर्वाचीनकालेषु हेमचन्द्रव्याकरणादिकमपि अत्रैव अन्तर्भवति। छान्दसं व्याकरणं लौकिकं व्याकरणम् इति प्रकारद्वयं। तृतीयः प्रकारः लौकिकवैदिक उभयविधं व्याकरणम् इति। तत्र आपिशलं व्याकरणं पाणिनीयं व्याकरणं च अन्तर्भवति। पाणिनीयव्याकरणे तु बहुलं छन्दसि इत्यादि रूपेण छन्दस्सम्बद्धसूत्राणि अपि प्रतिपादितानि, भाषायाम् इति रूपेण भाषासम्बद्धानि सूत्राणि अपि तत्र प्रतिपादितानि। यत्र भाषायाम् इति वा छन्दसि इति वा न वर्तते, प्रायशः तानि सूत्राणि छन्दसि भाषायाञ्च प्रवर्तन्ते इति ज्ञेयम्। इत्थञ्च पाणिनीयं यद्व्याकरणं वर्तते इदं लौकिकं वैदिकं च इति तृतीये प्रकारे इदं व्याकरणम् अन्तर्भवति। पाणिनिः तस्य शब्दानुशासनं च। पाणिनेः परिचयः त्रिकाण्डशेषे पुरुषोत्तमेन कृतः। पाणिनिस्तु आहिकः दाक्षीपुत्रः, शालङ्किपाणिनौ शालोत्तर्य इत्यादि रूपेण सः निरूपणं करोति त्रिकाण्डशेषे ग्रन्थे। दाक्षीपुत्रः इति नाम प्रसिद्धं। दाक्षीपुत्रस्य पाणिनेः इति रूपेण भाष्यकारैरपि पाणिनेः विषये प्रतिपादितमेव। अथ कालेन वर्षस्य शिष्यवर्गो महानभूत्, तत्रैकः पाणिनिर्नाम जडबुद्धितरोऽभवत् इति कथासरित्सागरे एकः श्लोकः उपलभ्यते। कथासरित्सागराख्ये ग्रन्थे आदौ एव व्याडेः विषये, कात्यायनस्य विषये कथा आरभ्यते। तस्मात् पाणिनिविषयककथाः अपि तत्र उपलभ्यन्ते। ये इच्छन्ति ते कथासरित्सागरग्रन्थम् उद्घाट्य पठितुम् अर्हन्ति। एवं हि एका कथा श्रूयते। पाणिनिः जडबुद्धिः अवर्तत इति। गुरुकुलम् अगच्छत्। गुरवः हस्तं दृष्ट्वा उक्तवन्तः, भवतः हस्ते विद्यारेखा एव न वर्तते इति। पश्चात् बालकः पाणिनिः अपृच्छत्, कस्मिन् स्थाने विद्यारेखा भवेत्, स्थानेऽस्मिन् किम् इति विद्यारेखायाः स्थानम् अवगत्य छुरिकया तत्र छेदनं करोति। सम्प्रति दृश्यतां विद्यारेखा आगता किल इति। तेन सन्तुष्टः गुरुः शास्त्राणि अध्यापयति इति परम्परायां श्रूयमाणा एका कथा। पश्चात् तपः कर्तुं यदा हिमालयं गच्छति, तत्र ईश्वरस्य ढक्कानादतः माहेश्वरसूत्राणि उत्पन्नानि। तानि सूत्राणि एव व्याकरणसंरचनायाम् एतस्य प्रेरणाभूतानि बभूवुः इत्यपि कथान्तरं श्रूयते। पाणिनेः शिष्याः तत्र प्रधानः कौत्सः इति। इदं कथं ज्ञायते इति चेत्, भाषायां सदवसश्रुवः इत्यस्मिन् सूत्रे महाभाष्ये एकम् उदाहरणं प्रदर्शितम्। उपसेदिवान् कौत्सः पाणिनिम् इति। अत्र उपसेदिवान् इत्यस्य अर्थं काशिकायां प्रतिपादितवन्तः। पाणिनिं नैकट्येन ज्ञातवान् कौत्सः इति। इत्थञ्च पाणिनिः कौत्सः पाणिनेः निकटवर्ती शिष्यः आसीत् इत्यपि एतदुदाहरणेन ज्ञायते।
तत्र प्रधानः शिष्यः कौत्सः इति। द्वितीयः शिष्यः कात्यायनः। कात्यायनः पाणिनेः शिष्यः इत्यपि एका परम्परा वर्तते, एकः सम्प्रदायः अस्ति। कात्यायनः पाणिनेः शिष्यो न, पाणिनिना प्रणीतस्य सूत्रजालस्य खण्डनाय वार्तिकानि लिखितवान् इत्यपि कथाः श्रूयन्ते। अस्तु कामं शिष्याः इति स्वीकृत्य एव वयम् एतावत्पर्यन्तमपि व्यवहारं कुर्वन्तः स्मः। कात्यायनस्य विषये अग्रिमे वार्तिककारविषयेषु उपपादनं करिष्यामि। पाणिनेः देशः शालातुरो नाम ग्रामः इति। शालातुरो ग्रामः, सः अभिजनः अस्यास्ति इति शालातुरीयः तत्र भवान् पाणिनिः इति वर्धमानस्य तत्र गणारत्नमहोदधिः इति, गणरत्नमहोदधिः प्रायः तत्रापि टङ्कनदोषः, गणरत्नमहोदधिः इति ग्रन्थः, तस्मिन् ग्रन्थे एकः उल्लेखः लभ्यते। गान्धारदेशे अयम् उत्पन्नः सम्प्रति विद्यमानस्य अफगान् स्थानस्य नाम पुरातनं तत्, तत्र उत्पन्नः इत्यपि तत्र कथाः श्रूयन्ते। अयं देशः पाणिनेः शालातुरः इति, तस्मात् तस्य शालातुरीयः इति नाम अपि वर्तते। अस्य तपस्थानं तत्र गोपर्वतमिति स्थानं शम्भोः प्रख्यापितं पुरा, यत्र पाणिनिना लेभे वैयाकरणिकाग्र्यता इति। यदा पाणिनिः तपश्चर्यार्थं गोपर्वतम् अगच्छत् तदा प्रत्यक्षीभूतः परमेश्वरः आयुन् इत्यादि रूपेण माहेश्वराणि सूत्राणि बोधयामास इति कथा। गोपर्वत नामकं स्थानम् अस्य तपस्थानमासीत्। ततः एव माहेश्वरसूत्राणि लब्ध्वा वृद्धिरेचि इत्यादि रूपेण अष्टाध्याय्याः संरचनं अकरोत् इति स्कन्दपुराणानुगत श्लोकेन ज्ञातुं शक्नुमः। इति सूत्रकारस्य पाणिनेः विषये। अपरः अपि वैयाकरणः संग्रहनामकग्रन्थं लिखितवान् व्याडिः इति। अस्य अध्ययनक्रमः परम्परायां न वर्तते प्रायशः। व्याडेः नामान्तरमपि वर्तते, दाक्षायणः इति। विस्तरेण उपदिष्टानाम् अर्थानां सूत्रभाष्ययोः निबन्धो यः समासेन संग्रहं तं विदो विदुः इति। यत्र सूत्रार्थविचाराः विस्तृतरूपेण कृताः तं ग्रन्थं संग्रहम् इति कथयन्ति। तस्य ग्रन्थस्य विषये महाभाष्ये संग्रहे एतत् प्राधान्येन चर्चितम् इति रूपेण उल्लेखः लभ्यते। महाभाष्यस्य व्याख्याने प्रदीपोद्योते नागेशभट्टैः संग्रहः व्याडिकृतः लक्षसङ्ख्यः ग्रन्थः इति। तस्मिन् ग्रन्थे 1,00,000 श्लोकाः वर्तन्ते इति एतेन ज्ञायते। तादृशः अयमेकः विशिष्टः ग्रन्थः। एतादृश शैली सम्प्रति बहु न द्रष्टुं शक्यते। सूत्रं सञ्जातं, व्याडेः संग्रहग्रन्थः अपि सञ्जातः। सूत्राणाम् उपरि वार्तिकानि बहवः लिखितवन्तः। महाभाष्यकारैः स्वकीयग्रन्थे एतेषां वार्तिककाराणां नाम उल्लिखितं वर्तते। तेषां नामानि एव सम्प्रति सङ्गृहीतानि। एतान् पञ्च विहाय अपि बहवः वार्तिककाराः सन्त्येव। तत्र कात्यायनः वररुचिः इति नाम्ना यः प्रसिद्धः, यस्य वार्तिकानि वयं सम्प्रति पठामः तत् भारद्वाजः, सुनादः, क्रोष्टा, बाणवः इति रूपेण पञ्चानाम् उल्लेखः महाभाष्ये लभ्यते। तदनुरोधेन अत्र अस्माभिः सङ्गृहीतम्।
इति वार्तिककाराणां विषये तत्र एकः प्रधानभूतः वार्तिककारः कात्यायनः इति वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम् इति परम्परानुगत मङ्गलश्लोके वाक्यकारं वररुचिम् इत्यनेन यः अस्माभिः स्मर्यते स एव कात्यायनः कात्यः पुनर्वसुः वररुचिः इत्यादि नामानि तस्य वर्तन्ते पुरुषोत्तमदेवेन त्रिकाण्डशेषकोशः इति एकः ग्रन्थः लिखितः तस्मिन् एतानि नामानि उपलभ्यन्ते अस्य देशः दक्षिणभारतम् इति वयं व्यवहरामः किमर्थमिति चेत् सिद्धे शब्दार्थसम्बन्धे इति वार्तिके महाभाष्ये यथा लौकिकवैदिकेषु इति वार्तिकस्य उत्तरभागे यथा लौकिकवैदिकेषु इत्यस्य व्याख्यानं कुर्वन् भाष्यकारः प्रियतद्धिताः दाक्षिणात्याः यथा लोके वेदे च इति प्रयोक्तव्ये लौकिकवैदिकेषु इति प्रयुञ्जते इति रूपेण कात्यायनस्य तद्धितेषु प्रियतां निरूपयति तस्मात् किञ्चित् अस्माभिरवगतं प्रियतद्धिताः दाक्षिणात्याः इति वाक्येन कात्यायनस्य देशः प्रायशः दक्षिणभारतमेव अवर्तत इति सूत्रं सञ्जातं व्याडेः सङ्ग्रहग्रन्थः परिसमाप्तः वार्तिकानि दृष्टानि पश्चात् एतस्य सूत्रस्य उपरि वार्तिकमपि समाश्रित्य भाष्यानि लिखितानि तत्र भाष्यकारः प्रथमः हेलराजः इति अनेतेन वार्तिकोन्मेषः इति वार्तिकपाठस्य उपरि एका व्याख्या कृता इदं च वाक्यपदीयस्य टीकायाम् अस्माभिरुपलब्धम् वाक्यकारस्यापि तदेव दर्शनम् इति वार्तिकोन्मेषे कथितमस्माभिः इति उल्लेखेन ज्ञायते अयं वार्तिकोन्मेषनामकं भाष्यं लिखितवान् अलिखत् इति अध्ययनपरम्परायां महाभाष्यकारः पतञ्जलिः प्रसिद्धः तेन उल्लिखितः ग्रन्थः व्याकरणमहाभाष्यमिति तच्च प्रसिद्धम् अस्य पतञ्जलेः नामानि गोनर्दीयः गोणीपुत्रः फणिभृत् शेषराजः इत्यादीनि आदिशेषः एव पतञ्जलि अवतारं सम्प्राप्य भूमौ अवातरत् इति सम्प्रदायः अतः फणिभृत् शेषराजः इत्यादीनि नामानि आगतानि गोनर्दीयः इति गोनर्दप्रदेशे अयं सञ्जातः गोनर्दप्रदेशात् अयम् आगतः गोनर्दप्रदेशीयः इति कृत्वा तस्य नाम गोनर्दीयः इति जातं गोण्याः पुत्रः इति कृत्वा गोणीपुत्रः इति च पतञ्जलेर्नाम अयं पतञ्जलिः न केवलं व्याकरणमहाभाष्यम् आरचयत् अपि तु योगसूत्रमपि सामवेदीय निदानसूत्रम् इति ग्रन्थमपि लिखितवान् आयुर्वेदे अपि एकं ग्रन्थम् अयं पतञ्जलिः अलिखत् परन्तु अस्य ग्रन्थस्य उपलब्धिः सम्प्रति न वर्तते एतस्य विषये एकः प्रसिद्धः श्लोकः वर्तते एव समेपि वयं जानीमः योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि इति योगेन चित्तस्य मलं योपाकरोत् यः अपाकरोत् पदेन वाचां मलं अशुद्धतां यः अपाकरोत् वैद्यकेन शरीरस्य मलं अशुद्धतां यः अपाकरोत् तम मुनीनां प्रवरं पतञ्जलिं प्राञ्जलिः आनतः अस्मि अहम् इति श्लोकस्य तात्पर्यम् अत्र उल्लिखितमस्ति वैद्यकेन शरीरस्य मलमपि अयम् अपाकरोत् इति परन्तु सः ग्रन्थः सम्प्रति प्रायशः नोपलभ्यते तस्मात् तद्विषयकज्ञानम् अतीव नास्माकं वर्तते महाभाष्यस्य
व्याख्यातारः बहवः सन्ति। सम्प्रति तु अस्माभिः कैयटाचार्यस्य प्रदीपग्रन्थः, नागेशभट्टस्य प्रदीपोद्योतग्रन्थः इति प्रसिद्धग्रन्थद्वयमेव ज्ञायते। बहवः महाभाष्यस्य उपरि व्याख्यानम् अकुर्वन्। तत्र भर्तृहरिः प्रधानः। भर्तृहरिः न केवलं महाभाष्यस्य उपरि व्याख्यानम् अकरोत्, सः नैकान् ग्रन्थान् आरचयत्। महाभाष्य दीपिका इति भाष्यस्य उपरि विद्यमानव्याख्याग्रन्थः, महाभाष्यकाण्डः इति वाक्यपदीयकाण्डः, भट्टिकाव्यम्। अत्र कदाचित् मतभेदः वर्तते, अनेन लिखितं व्यक्त्यन्तरेण लिखितम् इत्यादि। शतकत्रयम् इति तु प्रसिद्धमेव अस्ति। मीमांसाभाष्यं, वेदान्तसूत्रवृत्तिः इति नैकेषु शास्त्रेषु नैकान् ग्रन्थान् प्रणिनाय अयं भर्तृहरिः। इतोऽग्रे प्रसिद्धः कैयटः। तत्र कैयटो हि भाष्यव्याख्यायां भर्तृहरिमुपजीवति, स स्वयमेव कथयति। तथापि हरिवर्धनसारेण ग्रन्थसेतुना क्रममाणः शनैः पारं तस्य प्राप्तास्मि पुङ्गवत् इति भर्तृहरेः यद्मतं तदेव मतं पुरस्कृत्य कैयटः स्वकीय भाष्यव्याख्यानमकरोत्। भाष्यव्याख्यानस्य नाम महाभाष्यप्रदीपः इति तं ग्रन्थम् आरचयत् कैयटः इति। पश्चात् प्रदीपोद्योतः इति ग्रन्थः अपि वर्तते। ग्रन्थकर्तुः परिचयम् अन्यस्मिन् अंशे करिष्यामि। सम्प्रति अष्टाध्याय्याः वृत्तिकाराणां विषयेपि अस्माभिर्ज्ञातव्यम्। भारते व्याकरणाध्ययनपरम्परायां प्राधान्येन सम्प्रदायद्वयं द्रष्टुं शक्यते। कौमुदी सम्प्रदायः इति एकः सम्प्रदायः, काशिका सम्प्रदायः इति अपरः सम्प्रदायः। कौमुदी सम्प्रदाये वयं जानीमः व्याकरणसिद्धान्तकौमुदी, कदाचित् लघुसिद्धान्तकौमुदी प्रभृति, लघुसिद्धान्तकौमुदी, वैयाकरणसिद्धान्तकौमुदी, प्रौढमनोरमा, लघुशब्देन्दुशेखरः इति ग्रन्थाध्ययनपरम्परा वर्तते। काशिकापरम्परा इत्यपि वर्तते, यत्र अष्टाध्यायी सूत्रक्रममाश्रित्यैव अध्ययनं प्रचलति। काशिकापरम्परा इति काशिकाग्रन्थः अयमेकः वृत्तिग्रन्थः। अर्थात् यथा भट्टोजी दीक्षितः वैयाकरणसिद्धान्तकौमुदी इति अष्टाध्याय्याः सूत्राणाम् उपरि वृत्तिम् अलिखत्, तथा वामनजयादित्यौ अपि काशिका इति ग्रन्थम् आरचयताम्। अत्र अष्टाध्यायी क्रममाश्रित्यैव अध्ययनं भवति। वामनजयादित्यौ काशिकायाः कर्तारौ, काशिकायाः उपरि पदमञ्जरी इत्यादि व्याख्याग्रन्थाः अपि वर्तन्ते। पश्चात् महाभाष्यं समाश्रित्य इयं परम्परा अग्रे अध्ययनपथे गच्छति। सम्प्रति उपलभ्यमानपाणिनीयव्याकरणे महाभाष्यवाक्यपदीयाभ्यां पाश्चात्यकालिकः महत्त्वपूर्णग्रन्थः अयमेव इति। अर्थात् अष्टाध्यायीक्रमेणैव व्याख्यातः ग्रन्थः प्रसिद्धः अयमेव। उत्तरदेशेषु काशिकाध्ययनपरम्परा तत्र प्रचुरा वर्तते इति। वामनः जयादित्यः इति उभौ मिलित्वा काशिकाग्रन्थं रचितवन्तौ। कः कियन्तं भागं रचितवान् इत्यत्र विदुषां कश्चन विवादः वर्तते। अस्तु कामं, विवादे न अस्माकं मतिः, परन्तु एवम् उल्लेखाः उपलभ्यन्ते इति उल्लेखं निदर्शयिष्यामि।
अध्याय चतुष्टये जयादित्य नाम मुद्रितं वर्तते तथैव चतुष्टये वामनस्य नाम उल्लिखितं वर्तते इति उभाभ्यां मिलित्वा अनेन क्रमेण ग्रन्थः पञ्चमषष्ठाः जयादित्यवृत्तयः इतरे वामनकृतवृत्तयः इत्यभियुक्ताः इति एवं रूपेण तस्य प्रवर्तकः अनेन अष्टाध्याय्याः उपरि शब्दकौस्तुभः इति एकः वृत्तिग्रन्थः लिखितः भाष्यादिकं परिशील्य अनेन महान् ग्रन्थः अयम् आरचितः परन्तु पूर्णः ग्रन्थः सम्प्रति नोपलभ्यते केवलम् अर्धतृतीयाध्यायस्य चतुर्थाध्यायस्य च उपलब्धिर्वर्तते इति अर्धतृतीयाध्यायो नाम अर्धेन ऊनः तृतीयाध्यायः अर्धतृतीयाध्यायः इति सार्ध अध्यायद्वयम् इत्यर्थः तावतः भागस्य चतुर्थाध्यायस्य च उपलब्धिरस्ति न अन्येषां ग्रन्थभागानाम् इति शब्दकौस्तुभः इति अस्य प्रधानः ग्रन्थः पश्चात् भट्टोजीदीक्षितः सिद्धान्तकौमुदी इति ग्रन्थं रचयति यत्र अष्टाध्यायी क्रमः परित्यक्तः प्रक्रियार्थं संज्ञाप्रकरणं परिभाषाप्रकरणं पञ्चसन्धिप्रकरणं षड्लिङ्गप्रकरणं कारकप्रकरणं समासप्रकरणं तिङन्तं कृदन्तं तद्धितान्तम् इति नाम्ना प्रकरणशः विभागं कृत्वा अयं नूतनां प्रकारम् उपपादितवान् भट्टोजी दीक्षितेन्द्रेणैव ऐदं